अत चिरङ्गनाथसुप्रभातम् ब्रह्मादिदेवनिकरामुनयश्च सिद्धाः तिष्ठन्ति भक्तिविनतास्तव दर्शनार्थम् कृत्वाञ्जलिं शिरसि कीर्तितपुण्यगाधाः श्रीरङ्गनाथ भगवन् तव सुप्रभातम् प्रादुर्बभूव भगवांश्च सहस्रभानुः प्राच्यां दिशि प्रकटयां जगति प्रकाशम् प्रातर्भजन्ति किल भूमिसुराश्च सन्ध्याम् श्रीरङ्गनाथ भगवन् तव सुप्रभातम् पद्मानि साधु विकसन्ति च पुष्करिण्याम् पद्मा च पट्टमहिषी तव भाति पार्श्वे पद्माक्षपद्मनयनम् विकचय्य पश्य श्रीरङ्गनाथ भगवन् तव सुप्रभातम् गायन्ति वैष्णववरास्तव कीर्तिमेव वीणादिवाद्यसहिता विनतस्वभावाः आनन्दबाष्पपुलकाङ्कितपुण्यदेहाः श्रीरङ्गनाथ भगवन् तव सुप्रभातम् आपूर्यपुण्यसलिलैरपि सह्यजायाः कुम्भान्निधाय करमस्तकमण्डले च भृत्यास्तवालयपदम् धृतमाव्रजन्ति श्रीरङ्गनाथ भगवन् तव सुप्रभातम् साध्वीं च गां कुसुमकुङ्कुमगन्धयुक्ताम् कन्याश्च सुन्दरमुखीर्मुकुरम् मणिम् च सन्दर्शयन्ति पुरतस्तव दासवर्याः श्रीरङ्गनाथ भगवन् तव सुप्रभातम् गोविन्दकेशव मुकुन्द हरे मुरारे श्रीकान्तमाधव रघूत्तम रामशौरे नारायणाच्युत रमा प्रिय कृष्ण विष्णो श्रीरङ्गनाथ भगवन् तव सुप्रभातम् दास्ये नियुङ्क्ष्वदयया तव दासवर्गम् दामोदराश्रितजनावनबद्धदीक्ष सम्प्रार्थनीयमिदमेव सरोजनेत्र श्रीरङ्गनाथ भगवन् तव सुप्रभातम् यः प्रेमिकेन्द्ररचितम् हरिसन्निधाने प्रातः पठेत् प्रतिदिनम् परमम् पवित्रम् स्तोत्रम् मुकुन्दपदयोः परमाम् च भक्तिम् स प्राप्नुयाद्भगवतः कृपयैव नूनम्।